ॐ श्री परमात्मने नमः। अथ विंशोऽध्यायः। अथातो महारोगाध्यायं व्याख्यास्यामः। इति स्माह भगवान् आत्रेयः। चत्वारो रोगा भवन्ति आगन्तुवात पित्त श्लेष्म निमित्ताः। तेषां चतुर्णामपि रोगाणां रोगत्वम् एकविधं भवति। ऋक्सामान्यात् द्विविधा पुनः प्रकृतिरेषाम् आगन्तु निजविभागात्। द्विविधं चैषाम् अधिष्ठानं मनः शरीरविशेषात्। विकाराः पुनरपरिसङ्ख्येयाः। प्रकृत्यधिष्ठानलिङ्गायतनविकल्पविशेषा परिसङ्ख्येयत्वात्। मुखानि तु खल्वागन्तोर्नखदशनपतनाभिचाराभिशापाभिषङ्गाभिघात व्यधबन्धन वेष्टन पीडन रज्जुदहन शस्त्राशनीभूतोपसर्गादीनि। निजस्य तु मुखं वातपित्तश्लेष्माणां वैषम्यं। द्वयोस्तु खलु आगन्तु निजयोः। प्रेरणम् असात्मेन्द्रियार्थसंयोगः प्रज्ञापराधः परिणामश्चेति। सर्वेऽपि तु खलु एते अभिप्रवृद्धाश्चत्वारो रोगाः परस्परम् अनुबध्नन्ति। न चान्योन्येन सह सन्देहम् आपद्यन्ते। आगन्तु हि यथा पूर्वं समुत्पन्नो जघन्यं वातपित्तश्लेष्माणां वैषम्यम् आपादयति। निजे तु वातपित्तश्लेष्माणः पूर्वं वैषम्यम् आपद्यन्ते जघन्यं व्यथामभिनिर्वर्तयन्ति। तेषां त्रयाणाम् अपि दोषाणां शरीरे स्थानविभाग उपदेक्ष्यते। तद्यथा बस्तिः पुरीषाधानं कटिः सक्थिनी पादावस्थीनि पक्वाशयश्च वातस्थानानि। तत्रापि पक्वाशयो विशेषेण वातस्थानं। स्वेदो रसो लसिका रुधिरम् आमाशयश्च पित्तस्थानानि। तत्रापि आमाशयो विशेषेण पित्तस्थानम्। उरः शिरो ग्रीवा पर्वाणि आमाशयो मेदश्च श्लेष्मस्थानानि। तत्रापि उरो विशेषेण श्लेष्मस्थानम्। सर्वशरीरचरास्तु वातपित्तश्लेष्माणः सर्वस्मिन् शरीरे कुपिताः शुभाशुभानि कुर्वन्ति। प्रकृतिभूताः शुभान्युपचय बलवर्णप्रसादादीनि। अशुभानि पुनर्विकृतिम् आपन्ना विकारसंज्ञकानि। तत्र विकाराः सामान्यजा नानात्मजाश्च। तत्र सामान्यजाः पूर्वम् अष्टोदरीये व्याख्याताः। नानात्मजांस्तु इहाध्यायेऽनुव्याख्यास्यामः। तद्यथा अशीतिः वातविकाराः 40 पित्तविकाराः 20 श्लेष्मविकाराः। तत्रादौ वातविकारान् अनुव्याख्यास्यामः। तद्यथा नखभेदश्च विपादिका च पादशूलं च पादभ्रंशश्च पादसुप्तता च वातखुड्डता च गुल्फग्रहश्च पिण्डिकोद्वेष्टनं च गृध्रसी च जानुभेदश्च जानुविश्लेषश्च उरुस्तम्भश्च उरुषादश्च पाङ्गुल्यं च गुदभ्रंशश्च गुदार्तिश्च वृषणाक्षेपश्च सोपक्षेपस्तम्भश्च वंशनानाहश्च
श्रोणिभेदश्च विड्भेदश्च उदावर्तश्च खञ्जत्वं च कुब्जत्वं च वामनत्वं च त्रिकग्रहश्च पृष्ठग्रहश्च पार्श्वावमर्दश्च उदरावेष्टश्च रन्मोहश्च रद्रवश्च वक्षोदर्शश्च वक्षोपरोधश्च वक्षस्थोदश्च बाहुशोषश्च ग्रीवास्तम्भश्च मन्यास्तम्भश्च कंठोध्वंसश्च हनुभेदश्च ओष्ठभेदश्च अक्षिभेदश्च दन्तभेदश्च दन्तशैथिल्यं च मूकत्वं च वाक्संगश्च कषायास्यता च मुखशोषश्च अरसघ्नता च घ्राणनाशश्च कर्णशूलं च अशब्दश्रवणं च उच्चैः श्रुतिश्च बाधिर्यं च वर्त्मस्तम्भश्च वर्त्मसङ्कोचश्च तिमिरं च अक्षिशूलं च अक्षिव्यूदासश्च भ्रूव्यूदासश्च शङ्खभेदश्च ललाटभेदश्च शिरोरुक् च केशभूमिस्फुटनं च अर्दितं च एकाङ्गरोगश्च सर्वाङ्गरोगश्च पक्षवधश्च आक्षेपकश्च दण्डकश्च तमश्च भ्रमश्च वेपथुश्च जृम्भा च हिक्का च विषादश्च अतिप्रलापश्च रोक्षं च पारुष्यं च शावारुणावभासता च अस्वप्नश्च अनवस्थितचित्तत्वं च इत्यशीतिः वातविकारा वातविकाराणाम् अपरिसङ्ख्येयानाम् अविष्कृततमा व्याख्याताः। सर्वेषु अपि खलु एतेषु वातविकारेषु उक्तेषु अन्येषु च अनुक्तेषु वायोः इदम् आत्मरूपम् अपरिणामी कर्मणश्च स्वलक्षणं यद् उपलभ्य तद् अवयवं वा विमुक्तसन्देहा वातविकारम् एव अध्यवस्यन्ति कुशलाः। तद्यथा रोक्षं शैत्यं लाघवं वैषद्यं गतिः अमूर्तत्वम् अनवस्थितत्वं च इति वायोः आत्मरूपाणि एवं विधत्वाच्च वायोः कर्मणः स्वलक्षणं वायोः कर्मणः स्वलक्षणमिदमस्य भवति तं शरीरावयवम् आविशतः। तद्यथा श्रंस भ्रंश व्यास संग भेद साद हर्ष तर्ष कंप वर्त चाल तोद व्यथा चेष्टादीनि तथा खर परुष विशद सुशीरारुण वर्ण कषाय वीर समूखत्व शोष शूल सुप्ति संकोचन स्तंभन खंजतादीनि च वायोः कर्माणि तैरन्वितं वातविकारम् एवाध्यवस्येत्। तं मधुराम्ललवणस्निग्धोष्णैरुपक्रमैरुपक्रमेत स्नेहस्वेदास्थापनानुवासनानस्तः कर्म भोजनाभ्यङ्गोत्सादन परिषेकादिभिः वातहरैः मात्रां कालं च प्रमाणीकृत्य तत्रास्थापनानुवासनं तु खलु सर्वत्रोपक्रमेभ्यो वाते प्रधानतमं मन्यन्ते भिषजः। तद्यादित एव पक्वाशयम् अनुप्रविश्य केवलं वैकारिकं वातमूलं छिनत्ति। तत्रावजितेऽपि वाते शरीरान्तर्गता वातविकाराः प्रशान्तिम् आपद्यन्ते। यथा वनस्पतेः मूले छिन्ने स्कन्धशाखा प्ररोह कुसुम फल पलाशादीनां नियतो विनाशः तद्वत्। पित्त
पित्तविकारांश्चत्वारिंशतम् अत ऊर्ध्वम् अनुव्याख्यास्यामः। ओषश्च प्लोषश्च दाहश्च दवथुश्च धूमकश्च अम्लकश्च विदाहश्च अन्तर्दाहश्च अंशदाहश्च उष्माधिक्यं च अतिस्वेदश्च अंगस्वेदश्च अंगगन्धश्च अंगावदरणं च शोणितक्लेदश्च मांसक्लेदश्च त्वग्दाहश्च मांसदाहश्च त्वगवदरणं च चर्मदलनं च रक्तकोठश्च रक्तविस्फोटश्च रक्तपित्तं च रक्तमण्डलानि च हरितत्वं च हारिद्रत्वं च नीलिका च कक्षा च कामला च तिक्तास्यता च लोहितगन्धास्यता च पूतेमुखता च तृष्णाधिक्यं च अतृप्तिश्च आस्यविपाकश्च गलपाकश्च अक्षिपाकश्च गुदपाकश्च मेढ्रपाकश्च जीवादानं च तमः प्रवेशश्च हरितहारिद्रनेत्रमूत्रवर्चस्त्वं च इति 40 पित्तविकाराः पित्तविकाराणाम् अपरिसंख्येयानाम् आविष्कृततमा व्याख्याताः। सर्वेष्वपि खल्वेतेषु पित्तविकारेषु उक्तेषु अन्येषु च अनुक्तेषु पित्तस्य इदम् आत्मरूपम् अपरिणामि कर्मणश्च स्वलक्षणं यद् उपलभ्य तद् अवयवं वा विमुक्तसन्देहाः पित्तविकारम् एव अध्यवस्यन्ति कुशलाः। तद्यथा औष्ण्यं तेक्ष्ण्यं द्रवत्वम् अनतिस्नेहो वर्णश्च शुक्लारुणवर्जो गन्धश्च विश्रो रसौ च कटुकाम्लौ सरत्वं च पित्तस्यात्मरूपाणि एवं विधत्वाच्च पित्तस्य कर्मणः स्वलक्षणम् इदम् अस्य भवति तं तं शरीरावयवम् आविशतः। तद्यथा दाहोष्ण्य पाक स्वेद क्लेद कोथ कंडु श्रावरागा यथा स्वं च गन्धवर्णरसाभिनिवर्तनं पित्तस्य कर्माणि तैरन्वितं पित्तविकारम् एवाध्यवस्येत्। तं मधुर तिक्त कषाय शीतैरुपक्रमैरुपक्रमेत स्नेह विरेक प्रदेह परिषेकाभ्यङ्गादिभिः पित्तहरैः मात्रां कालं च प्रमाणीकृत्य विरेचनं तु सर्वोपक्रमेभ्यः पित्ते प्रधानतमं मन्यन्ते भिषजः। तद्यादित एवामाशयम् अनुप्रविश्य केवलं वैकारिकं पित्तमूलम् अपकर्षति। तत्रावजिते पित्तेऽपि शरीरान्तर्गताः पित्तविकाराः प्रशान्तिम् आपद्यन्ते। यथाग्नौ व्यपोढे केवलम् अग्निगुग्रेहं शीतीभवति तद्वत्। श्लेष्मविकारांश्च 20 अत ऊर्ध्वं व्याख्यास्यामः। तद्यथा तृप्तिश्च तन्द्रा च निद्राधिक्यं च स्थैमित्यं च गुरुगात्रता च आलस्यं च मुखमाधुर्यं च मुखस्रावश्च श्लेष्मोद्गीरणं च मलस्याधिक्यं च बलासकश्च अपक्तिश्च हृदयोपलेपश्च कण्ठोपलेपश्च धमनीप्रतिचयश्च गलगण्डश्च अतिस्थूल्यं च शीताग्निता च उदर्दश्च श्वेतावभासता च श्वेतमूत्रनेत्रवर्चस्त्वं च इति 20 श्लेष्मविकाराः श्लेष्मविकाराणाम् अपरिसंख्येयानाम् आविष्कृततमा व्याख्याता भवन्ति। सर्वेष्वपि खलु एतेषु श्लेष्मविकारेषु उक्तेषु अन्येषु च अनुक्तेषु श्लेष्मणः इदम् आत्मरूपम् अपरिणामि कर्मणश्च स्वलक्षणं यदुपलभ्य तद् अवयवं वा विमुक्तसन्देहाः श्लेष्मविकारम् एवाध्यवस्यन्ति कुशलाः।
तद्यथा स्नेह शैत्य शोक्य गौरव माधुर्य स्थैर्य पैच्छिल्य मात्सर्याणि श्लेष्मणः आत्मरूपाणि एवं विधत्वाच्च श्लेष्मणः कर्मणः स्वलक्षणम् इदम् अस्य भवति तं तं शरीरावयवम् आविशतः तद्यथा श्वेत्य शैत्य कंडु स्थैर्य गौरव स्नेह सुप्ति क्लेदोपदेह बंध माधुर्य चिरकारित्वानि श्लेष्मणः कर्माणि तैरन्वितं श्लेष्म विकारम् एवाद्यवस्येत् दम कटुक तिक्त कषाय तीक्ष्णोष्ण रुक्षैः उपक्रमैः उपक्रमेत स्वेद वमन शिरोविरेचन व्यायामादिभिः श्लेष्महरैः मात्रां कालं च प्रमाणीकृत्य वमनं तु सर्वोपक्रमेभ्यः श्लेष्मणि प्रधानतमं मन्यन्ते भिषजः तद्यादित एव आमाशयम् अनुप्रविश्य उरोगतं केवलं वैकारिकं श्लेष्ममूलम् ऊर्ध्वम् उक्षिपति तत्रावजिते श्लेष्मण्यपि शरीरान्तर्गताः श्लेष्मविकाराः प्रशान्तिम् आपद्यन्ते यथा भिन्ने केदारसेतौ शालीयव षष्टिकादीनि अनभिष्यन्द्यमानान्यम्भसा प्रशोषम् आपद्यन्ते तद्वत् इति भवन्ति चात्र रोगमादौ परीक्षेत ततोऽनन्तरमौषधम् ततः कर्माभिषक् ज्ञानपूर्वं समाचरेत् यस्तु रोगम् अविज्ञाय कर्माण्यारभते भिषक् अप्यौषधविधानज्ञस्तस्य सिद्धिर्यदृच्छया यस्तु रोगविशेषज्ञः सर्वभैषज्यकोविदः देशकालप्रमाणज्ञस्तस्य सिद्धिरसंशयम् तत्र श्लोकाः संग्रह प्रकृतिर्देशो विकारमुखमीरणम् असन्देहोऽनुबन्धश्च रोगाणां सम्प्रकाशितः दोषस्थानानि रोगाणां गणानात्मजाश्च ये रूपं पृथक् च दोषाणां कर्म चापरिणामि यत् पृथक्त्वेन च दोषाणां निर्दिष्टा समुपक्रमा सम्यक् महति रोगाणाम् अध्याये तत्त्वदर्शिना इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने महारोगोऽध्याय यो नाम विंशोऽध्यायः समाप्तो रोगचतुष्कः इति श्री धन्वन्तरिरर्पणमस्तु।